ज्ञानमुद्रां कराग्रे ददत मृगकक्षं चन्द्रचूडं त्रिनेत्रं वेदविदभूषं दक्षिणामूर्ति। तत्र अवयविनो अभेदं प्रतिपाद्य एवं शैवशास्त्र रीत्या भगवतः शिवस्य सर्वभावत्वं सर्वात्मकत्वं साधितं एतावता। अस्मिन् अपरापि युक्तिः दीयते। एक काचित् वेदांत प्रक्रियाम् अवलंब्य शब्दादिर्ग्रहणं नास्ति तद्वद् सर्वपदार्थानां जगत्यैक्ये स्थितः शिवः शब्दादिर्ग्रहणं नास्ति पूर्वापर सहोदितैः। यतो हि अति यथा वेदांत सिद्धांते वर्तते निर्विकल्पे तु वाक्यार्थे शाब्दो बोधो नहि क्षमः। कथम एवमेव जगदैक्य शिवरूपता उपपादिका ये शब्दादिर्ग्रहणं नास्ति पूर्वापर सहोदितैः। यतः शब्दस्पर्श रूपादि विषयस्य सर्वस्य अशब्दमस्पर्शमरूप नित्यमगन्धवच्च यत् इत्यादि रीत्या तत्र शब्दादिर्ग्रहणं न भवति। सर्वात्मकत्वे मनसः प्रेरणं कस्मात् प्रागज्ञाने बिना प्राज्ञानेन बिना स्थिता सर्वैकता अत एवात्र तथा सौषुप्तबोधनम्। अतः प्राज्ञानेन विना स्थितः मनसः यदि शब्दादीनां ग्रहणं तर्ह्येव भवति पूर्वापर सहोदितैः। शब्दादीनाम् अनुक्रमणिका भवति वर्णानां। पुरा किं प्रोक्तम् इदानीं किम् उच्यते अग्रे किं वक्ष्यति इत्यादि रीत्या तत्र मनसः प्रेरणं कस्मात् प्रज्ञानेन विना स्थिता। प्रज्ञानेन प्राज्ञानं प्राक् मनसः प्रेरणं न सिद्ध्यति। अत एव सर्वैकता अत एवात्र तथा सौषुप्तबोधनम्। यतो हि सौषुप्तबोधनं सुप्तप्रतिबद्धन्यायेन सर्वत्र सर्वैकता अत एवात्र सर्वेषाम् एकत्वं सर्वेषां भावानाम् और शिवस्य च सर्वात्मकत्वम् अनयापि रीत्या सिद्ध्यति। सौषुप्तबोधनम् इति रीत्या सुप्तप्रतिबद्धन्यायेन अपि शिवस्य एकता सिद्ध्यति। अतएव च अत्र जगति घटते कथम निमित्तस्य प्राग्योगायोगचोदितैः योगे जागृत इव स्यात् तस्मात् सर्वं शिवात्मकम्। ये जगतः निमित्तस्य प्राग्योग्या योग इत्यादि मीमांसा पुरा यत् कृतं कथं तत्सर्वं जागृतावस्थां संबध्नाति। जागृतावस्था विषयकम् एव एतत् सर्वम् और तस्मात् सर्वं शिवात्मकम्। तत् कारण और तस्मिन् अंतर्वर्तीषु अवस्थासु अस्य ये उपादान कारणत्वं निमित्त कारणत्वं इत्यादिकं न संगच्छति। तर्हि प्राक् शब्दादि ज्ञानेन योगे जागृत अवस्था एव स्यात् तस्याः तथात्वलक्षणात्। प्राक् शब्दादि ज्ञानस्य निमित्तस्य विरहे कथं प्रबोधः तदेततैव स्याद् विद्येकत्वे शिवत्वाख्याति प्रक्रिया मात्रम् एतत् शिव तदेतदेव स्याद् विद्यैकत्वे शिवत्वाख्याति प्रक्रिया मात्रम् एतत् स्यात्। प्रक्रियादशायां निमित्तस्य शब्दादि ज्ञानस्य निमित्तं विना अपि प्रबोधः यदि भवति तत् प्रक्रियादशायां भवति इत्येव अर्थः। प्रक्रिया मात्रम् एतत् स्यात्। एतत् शिवत्व आख्याति प्रक्रिया मात्रम्। तीव्र शब्दादिकेन अज्ञानेन अपि आवरणे कृते सौषुप्त विनिवृत्तिरिति च परोक्तं कुतः प्रमाणात् सिद्धम् इति च न निश्चायकम्। यदि एकस्तु शब्दादिविद किमपि न शृणोति प्रसुप्तः किंतु तीव्र शब्दादि प्रयोगेन कांस्यादि निनादेन जागृत अवस्थायाम् आयाति सुषुप्ति निवृत्तिर्भवति। तो अत्र कुतः प्रमाणात् सिद्धम् इति न निश्चायकम्। अस्य प्रतिवादिना अत्र आशंक्यते।
सामान्य रूपता वा अस्ति सा चाभिन्ना विशेषतः भिन्ना भिन्नात्मकः क्वापि पदार्थस्तादृगिष्यते। सा सुषुप्ति निवृत्ति सामान्य रूपा वा सर्वेषां शावलेयादीनां विशेषाणाम् ऐक्यात्मिका अस्ति सा च भिन्ना तेभ्यो विशेषेभ्यः भिन्ना भिन्नात्मको हि पदार्थः सांख्यार्हतादिदर्शने यथा प्रतीयते तादृक् वा तस्यैष्यते स च तत्त्वस्य ऐक्यं विना न स्यादिति वक्ष्यमाणेन सम्बन्धः। ये पूर्व प्राक्तनेन सम्बन्धः स्पष्टं नास्ति। पृथक् उपरिष्टात् किञ्चित् दृष्ट्वा आगच्छामि। मनसः प्रेरणं कस्मात् प्राज्ञानेन विना स्थिता सर्वैकता अत एव अत्र तथा सौषुप्तबोधनम्। योगे प्रयोग घटते कथम निमित्तस्य प्राग्योगायोगचोदितैः योगे जागृतावस्थैव स्यात् तस्मात् सर्वं शिवात्मकम्। तो ये जागृत अवस्था कीदृशी वर्तते अस्य मीमांसा क्रियते। नहीं, इदानीं सुषुप्तः यदा शब्दं श्रुत्वा उत्तिष्ठति इति उच्यते जागरति इति, तदानीं किं श्रुत्वा वा प्राग् योगात् निमित्तं किं शब्दः तस्य योगः पूर्वमस्ति न वा इति। अस्ति चेत् पूर्वं तर्हि जागृतावस्था पूर्वमेव आसीत् इति गम्यते। योगे जागृतावस्था एव तस्मात् सर्वं शिवात्मकं। सामान्य रूपता वा अस्ति सा चाभिप्रेता सा च भिन्ना विशेषता भिन्ना भिन्नात्मिका क्वापि पदार्थस्तादृगिष्यते। ये जागृतावस्था विषयकं वेतत् उक्तं। कथं नहीं, सुषुप्तेः उत्थितेः सौषुप्तबोधने किं निमित्तमिति विचार्यते। सौषुप्तबोधने निमित्तं प्राग् योगायोगचोदितैः घटते इति। कथं घटते इति प्रश्नः। यदि शब्दरूपनिमित्तं सुषुप्तबोधनात् प्राग् घटते तर्हि सुषुप्तबोधात् प्रागेव जागृतावस्था अस्ति इति गम्यते। अन्यथा शब्दसम्बन्धः एव न स्यात् खलु सुषुप्तस्य। तर्हि योगे जागृतावस्थैव तस्मात् सर्वं शिवात्मकम्। अग्रे सा अवस्था योगे या अवस्था भवति सा अवस्था सामान्य रूपता यद्वा अग्रे उपरि क्रियतम्। सामान्य रूपता च सर्वेषां शावलेयादीनां गवादीनां विशेषात्मिका अस्ति सा च भिन्ना तेभ्यः विशेषेभ्यः भिन्ना भिन्नात्मको हि पदार्थः सांख्यार्हतादिदर्शने यथा प्रतीयते तादृग् वास्तव इष्यते स च तत्त्वस्य ऐक्यं विना न स्यात् इति वक्ष्यमाणेन सम्बन्धः। ये सम्बन्धः पश्चात् वर्तते। अस्य सर्वेषां विशेषणानाम् ऐक्यम् अच्छा सा च वक्ष्यमाणेन सम्बन्धः अग्रे भवति। बौद्धस्य चेत् न सामान्यम् अनुमानं निवर्तते तथा सुवर्णभाण्डेषु न तथा हेमताम्रयोः सुवर्णमानता इत्युक्ते शून्यता किं प्रतीयते। बौद्धानां बौद्धस्य चेत् अतः सामान्यं बौद्धस्य नास्ति। तदनुमानं सामान्यविषयम् अभीष्टं हीयते। तदा सामान्यं विना यथा सुवर्णमानया इत्युक्ते सवर्ण-केयूरादिषु अर्थेषु प्रतीतिः न तथा हेमताम्रयोः। हेम्न एव प्रतीतेः। कटककेयूरादिषु न कस्यचित् परित्यागः अन्यस्य अपोहस्यापि सामान्यत्वे अभ्युपगते किं सुवर्णमानया
शून्यता प्रसज्य प्रतिषेधरूपा प्रतीयते। विशेषस्पर्धविरहात् हेतोः जी। अपि तु आसौ वर्ण। सौवर्ण, हाँ एतावता तु स्पष्टमेव। जी। ये अन्यापोहस्यापि अन्य ताम्रादीनाम् अपोह, ये अत्र अपोहवादः अपि शङ्कितः वर्तते। हम्म। बौद्धानाम् एकः अपोहवादः अन्यापोहवादः वर्तते। जी। तत्र सामान्ये सुवर्णादीनां ताम्ररजतकांस्यादीनां व्यावर्तने सति सुवर्ण एव अवतिष्ठते सुवर्णपदम् इति एतेषाम् अपोहवादः वर्तते। अपोहवादः प्राचीनबौद्धानाम् अस्ति, अन्यापोहवादः नूतनबौद्धानाम् अस्ति। तो अपोहस्य अन्यापोहस्य अपि सामान्यत्वे अभ्युपगते किं सुवर्णं मानय इति शून्यता प्रसज्य प्रतिषेधरूपा प्रतीयते विशेषस्पर्धविरहात् हेतोः अपि तु असौवर्णव्यावृत्ता सुवर्णप्रत्यवमर्शकारिणः त एकताम् आपद्यमाना विशेषा एव इति क्वचित् कदाचिदपि युज्यते इति काक्वा व्याख्येयम्। येषां मते यदि सुवर्णं मानीय इति तो तत्र ताम्रस्पर्शविरहात् हेतोः अपि तु असौवर्ण व्यावृत्ताः सुवर्णव्यतिरिक्तं व्यावृत्य सुवर्णप्रत्यम अवमर्शकारिणः त एकताम् आपद्यमाना विशेषा एव कदाचित् युज्यते अन्यत् किमपि वा इति काक्वा सोपहासः किञ्चित् असत्कारपूर्वकं व्याख्येयम्। परमतत्वात् परमतं वर्तते। न कदाचित् अपि एतद् युज्यते और न कदाचित् अपि एतद् युज्यते विशेषस्पर्श विरहात् कदाचिदपि युज्यते। तथा सुवर्णभाण्डेषु न तथा यथा सुवर्णभाण्डेषु न तथा हेमताम्रयोः। सुवर्णमानय इत्युक्ते शून्यता किं प्रतीयते। हेमताम्रयोः विशेषस्पर्शविरहात् कदाचिदपि विशेषविरहात् कदाचिदपि युज्यते। न तत्त्वैकस्य विना न स्यात् एकस्यैव विरुद्धता सामान्येन विशेषेण कथम् एकस्य योगिता। न स्पष्टम्? अस्य व्याख्या अवलोक्यते। ये द्वित्रिः श्लोकानाम् आहत्य येषाम् अन्वयः भवति। एकैकं कृत्वा अन्वयः न शक्यते, यतोहि प्रसङ्गः बहु दीर्घम् अस्ति। न कदाचिद् अपि एतद् युज्यते शून्यतापि भाति इति तदेतत् चित्रं तदेतत् चित्तस्य पदार्थेषु ऐक्यं विना न स्याद् एकस्यैव अर्थस्य परस्पर विरुद्धत्वात्। एतद् युज्यते शून्यतापि न कदाचित् अपि एतद् युज्यते शून्यतापि भाति एवं कदानीमपि न भवति। कदा सुवर्णप्रत्यवर्षकारिणः यदि प्रयोजकवृद्धः सुवर्णम् आनयेति कस्मैचित् प्रयोज्यवृद्धम् आदिशति सुवर्णमानय इति किं सुवर्णमानय इति शून्यता प्रसज्य प्रतिषेधरूपा प्रतीयते। विशेषस्पर्शा स्पर्शविरहाद् हेतोः अत्र विशेष अयमेव अंशः नावगम्यते। हाँ जी, प्रतिषेधाभावः हाँ अत्र कथम् इदानीं प्रसक्तः इति एव। हाँ हाँ प्रसज्य प्रतिषेधरूपा शून्यता किं प्रतीयते, किं सुवर्णमानया इति प्रतीयते। हाँ हाँ तो विशेष कदाचिदपि हाँ श्रवणं श्रवणं तो एकतामापद्यमाना विशेषा एव इति कदाचिदपि युज्यते इति काक्वा व्याख्येयम्। न कदाचिदपि एतद् युज्यते शून्यतापि भाति इति तदेतच्चित्तत्वस्य एतत् न कदाचित् एतत् युज्यते। ये सुवर्णप्रत्यवर्षकारिणः एकतामापद्यमाना विशेषा इति न युज्यते, विशेषा इति न युज्यते, न शून्यतापि भाति। उभयोः परस्पर विरुद्धत्वात् अग्रे हेतुः वर्तते। तदेतत् चित्तत्वस्य तदेतत् ये कथं परस्पराविरुद्धत्वात् ये एतद् न युज्यते, एतद् युज्यते शून्यतापि भाति इति न भवति।
येषां योगः सुवर्ण व्यावृत्ताः सुवर्ण प्रत्यमकारिणः एकतायाः योगः विशेषताया वा योगः और शून्यतापि सहैव युगपत् न भाति न प्रतिभाति न प्रतिभासतः तदेतच्चित्तत्वस्य पदार्थेषु ऐक्यं विना स्यात् एकस्यैव अर्थस्य परस्पर विरुद्धत्वात्। यदि चित्तत्वम् एक एव सर्वपदार्थेषु तत् उभयोः एकस्यैव अर्थस्य परस्पर विरुद्धत्वात् अचिद्रूपस्य बाह्यस्य एतत् न घटते तद् व्यनक्ति सामान्येन इत्यभेदेन विशेषेण इति भेदेन। बाह्यस्य अचिद्रूपस्य एतत् न घटति एवं न भवति बाह्ये अचिद्रूपे तद् व्यनक्ति सामान्येन कथं न भवति इति सामान्येन अत्यन्तभेदः सामान्येन इति अभेदेन अभेदेन सामान्ये तु अभेदः विशेषे तु भेदः चित्तत्वस्य पुनः स्वच्छन्दत्वात् न विरोध इत्युक्तं प्रतिभिज्ञायामेव। तत्र चित्तत्वस्य यथा पुरा प्रोक्तं प्रभोः स्वातन्त्र्यं प्रभोः किं सामर्थ्यमेव तत्र हेतुः अभेदे भेदः भेदे च अभेददर्शनम् अभेदे च भेददर्शने दर्शनं भगवतः परमेश्वरस्य किं शक्त्या परमेश्वरस्य स्वातन्त्र्य शक्त्या एवं भवति। इहापि चित्तत्वस्य पुनः स्वच्छन्दत्वात् न विरोध इत्युक्तं प्रतिविज्ञायामेव। एकतत्वं विनयितच्च व्यवहारो न जायते शब्दार्थयोर्न संबंधो भिन्नयोर्भिन्नदेशयोः विरुद्धरूपयोर्भिन्न करणग्राह्ययोरपि मुखे शब्दो भूमौ च विद्यते अर्थः क्व संगमः अमूर्त एको मूर्तश्च द्वितीयो योगिता कथम। यत एकचित्वात्मतां विना व्यवहारो न जायते। शब्दार्थ व्यवहारः एकस्य यदि एकस्य चिदात्मनि किम् आधारभूते सति शब्दार्थ व्यवहारः न सिद्ध्यते। यदि एकतत्वं स्यात् चेत् तर्हि एव व्यवहारः भवति। शब्दार्थयोर्न सम्बन्धः भिन्नयोर्भिन्नदेशयोः। यदि एकस्मिन् देशे शब्दः अपरस्मिन् देशे अस्य अर्थः तो तयोर् सम्बन्धः न भवति। यथा तत्र प्रतिविज्ञायां परात्रिशिकायाम् उदाहरणं दत्तं। वितुषित गोधूमतण्डुलानि वितुषित गोधूमतण्डुलं चौर इति सिन्धुदेशे अस्य अर्थः चौर इति अस्य देशः भवति। वितुषित गोधूमतण्डुलस्य चौर इति पर्यायः भवति और अन्यत्र तस्करः भवति। चौर इत्यस्य तस्करः भवति। भिन्नयोः शब्दार्थयोः सम्बन्धः भिन्न भिन्न देशस्थितयोः सम्बन्धः सम्बन्ध व्यवहारः न जायते एकतत्वं विना। एकचित्तात्मकता अत्र साध्यते। विरुद्धरूपयोर्भिन्न करणग्राह्ययोरपि मुखे हि शब्दा भूमौ च विद्यते अर्थः क्व संगमः। शब्दः मुखे वर्तते अर्थः क्वचित् अन्यत्र वर्तते। घट इति उच्चारिते सति घटः घट इति उक्ते सति पृथिव्यां भूमौ घटः वर्तते। घकार टकार शब्दः मुखे वर्तते तो उभयोः संगमः क्व विद्यते। एकः अमूर्तः शब्दः अव्यक्तम् अमूर्तं द्वितीयः घट इति पृथुबुद्ध्याकारः कर्पद्वयः मिलितः आकृति विशेषः। एवं सति ऐक्यपरामर्शो भिन्नयोरपि न स्यात् यदि चित्तैक्यत्वं न स्यात् चित्त्वात्मक एकचित्त्वात्मता न स्यात्। ये अत्र भवता किं कश्चित् श्वानः पालितः? नहीं बहिः सिंचरणः। अच्छा अच्छा अच्छा।
भवतां विलासः कस्मिन् तले वर्तते? प्रथमे द्वितीये? प्रथमतले हाँ, प्रथमतले प्रथमतले। अच्छा, फर्स्ट फ्लोर इति। फर्स्ट फ्लोर। तथात्मा तथात्मादेः अदृष्टस्य तच्छब्दैर्योगिता कथम् कथम? असतः शशशृङ्गादेः शशशृङ्गादिना अन्वयः घटते जातु चेत् एवम् असतां व्यवहार्यता था, शब्देन चेत् शब्देन तदेवं हि सर्वसंसारनाशता असत्य व्यवहारेण तादृगेव जगत्। तादृगेव जगद् भवेत्। यदि असद्व्यवहारेण जगतः अपि असत्यत्व प्रसङ्गः उपस्थास्यति, तस्मात् आत्मादेरदृष्टस्य तत्शब्दैर्योगिता गतम्। अदृष्टानाम् आत्मा इत्यादीनाम् आत्मशब्दादिभ्यः शब्दादेः तच्छब्दयोगः योगः कथम्? कथं भवति? असतः शशृङ्गादीनाम् असतां शशृङ्गादीना अन्वयः घटते जातुचित् नैव असतां व्यवहार्यता, यतोहि असद्वस्तूनां व्यवहार्यत्वं न भवति। जी शशृङ्गादो आनय अपनय इत्यादि व्यवहाराणां तत्र संगतिः नास्ति। अतएव शब्देन चेत् तदेवं हि सर्वसंसारनाशता। असत्य व्यवहारेण तादृगेव जगत् भवेत्। सत् शब्देनैव चेत् तदेवं हि शब्देन अप्रत्यक्षस्य आत्मादेः सशृङ्गादेश्चासतः कथम् आत्मादिशब्देन सशृङ्गादिशब्देन च खपुष्पस्यापि खपुष्पे शब्देन योजनम् अर्थात् कथमपि न इति। यावत् तु स्पष्टम्। जी नैवं दोषः इदानीम् अस्य परिहारः क्रियते। असतामेव हि शब्देन व्यवहार्यता शब्दानाम् असद्विषयत्वात्। यदि तदेवं हि सर्वस्य संसारस्य नाशः प्राप्नोति। असताम् एव हि शब्देन व्यवहारता शब्दानाम् असद्विषयत्वात्। ये असतां शब्दे असता शब्दानां यदि असद्विषयत्वं, तर्हि असताम् एव शब्देन तेषां व्यवहारः भवति। यदि तदेवं हि सर्वस्य संसारस्य नाशः प्राप्नोति, तद्व्यनक्ति असत्येन शब्दव्यवहारेण तादृशम् असत्यत्वेन जगद् भवेत् जगदश्च प्रतिभासन शब्दः। यदि असत् शब्दानाम् असत् शब्देभ्यः जगद्व्यवहारः स्यात्, तर्हि जगतः उच्छेदः स्यात्। तद्व्यनक्ति तथाभिनवजातस्य तन्नाम्ना संगमः कथं तत्संगमस्य सत्यत्वे यन्त्रवश्यादिकं कथं? तस्माद् ऐक्येन तत्त्वस्य सर्वं तदभियुज्यते व्यतिरिक्तेन शब्देन मन्त्रेण अनतिरेकिणा कथं न देवदत्तस्य यज्ञदत्तवदाख्यया अत्र संकेति तत्त्वात् चेत् संकेतेनात्र किं कृतम्? ये बहुनामा ब्राह्मणाः सन्ति इति कश्चित् स्मृतिवाक्यम् एतत्, यद्वा आरण्यके ब्राह्मणेषु वा वर्तते। किं वाक्यं श्रीचरण? यदि इमे उपनिषदः सोमानन्दपादेन यदि उपनिषदः अधीयते, ब्राह्मणस्य पुत्रः जायते, एवं बृहदारण्यके वर्तते, बृहदारण्यकोपनिषदे, तर्हि यस्य एवं विधा प्रतिपत्तिः न स्यात्। कथं न देवदत्तस्य यज्ञमद्य यज्ञदत्तवदाख्यया अत्र संकेतितत्वात् चेत् संकेतेनात्र किं कृतम्? ऐक्येन तत्त्वस्य ऐक्ये सति सर्वं तस्माद् ऐक्येन तत्त्वस्य सर्वं तदभियुज्यते व्यतिरिक्तेन शब्देन मन्त्रेण अनतिरेकिता। संगमस्य असत्यत्वे यन्त्रवश्यादिकं कथं? यन्त्रेण यन्त्रानिर्माणेन वश्यता भवति, तत्र यन्त्रस्य साध्यस्य नाम इत्यादिकं लिख्यते। तो तस्मात् यज्ञ इत्येव अस्य टिप्पण्यां किं लिखितम्? टिप्पणी इतः परं नास्ति श्रीचरण। अतः परं व्याख्या न लभ्यते। अच्छा, इतः परं कुत्रापि नास्ति, मूलमात्र। व्याख्या न लभ्यते। कथं न केनचित् विदुषा तु लिखितम्, अपरेण केनचित् विदुषा लिखितम्।
तदा अभिनवजातस्य तन्नाम्ना संगमः कथं यत्पुरा अनेन उक्तं यदेकदेशस्मिन् मुखे शब्दः वर्तते भूमौ तस्य अर्थः वर्तते अत्र शब्दार्थयोः अविनाभावः न शक्यते तदुक्तं बौद्धाः शब्दार्थयोः ये मन्ये बौद्धानामेव पूर्वपक्षाय एतावता चलति अभिनवजातस्य तन्नाम्ना संगमः कथं तत्संगमस्य अत्र केवलं मूलं वर्तते। जी मूलमात्रं वर्तते, इतः परं तु मूलमात्रम्। अच्छा केन चतुर्वेदी महाभागेन लिखितम् अस्य तस्य साहाय्येन व्याख्यायते। ननु शब्दार्थयोः परस्परं भिन्नत्वे यज्ञदत्तरूपानुपूर्वीतः देवदत्तस्य व्यक्तेर्बोधः कथं न भवति। ये अस्माकं तत्र एकः मतम् अस्य नागार्जुनपादस्य धर्मकीर्तेर्मतं भवति नागार्जुनेन यदि शब्दार्थयोर्सम्बन्धः औत्पत्तिकं नित्यं नास्ति तर्हि अग्निहोत्रं जुह्यात् इत्यस्य अर्थः गोमांसं भक्षयेत् इत्यर्थः कथं न भवति। तर्ह्येव न भवति यतोहि शब्दस्य अर्थेन नित्यः सम्बन्धः। येषु बौद्धेषु ये प्राञ्चाः ब्राह्मणाः ये बौद्धाः सञ्जाता तेभ्यः अपि शब्दार्थयोर्नित्यः सम्बन्धः स्वीकृतः। तर्हि एव न च यज्ञदत्तानुपूर्व्याः यज्ञदत्तव्यक्तौ संकेतो न च देवदत्तव्यक्तौ इति यज्ञदत्तस्य एव बोधो जायते न देवदत्तस्य इति चेत् तर्हि इदं तावद् वक्तव्यं यत् संकेतस्य अत्र बोधे किं कार्यं किं शब्दार्थयोः योगो विधीयते संकेतेन न तु संभवति यतोहि यज्ञदत्तस्य उच्चारणकर्ता मथुरायां वर्तते। ये मन्ये धर्मदत्त चतुर्वेद महाभागानां व्याख्या वर्तते। येषां संयोगश्चेत् न दूरेषु मूर्तामूर्तेषु युज्यते शब्दस्य उच्चारितध्वंसात् नष्टद्वयेन च। यदि संयोगः मन्यते दूरेषु मूर्तामूर्तेषु शब्दस्य उच्चारितध्वंसात् नष्टानष्टद्वयेन च प्राक्तनं शब्दम् उच्चारिते यदि उच्चारणेन शब्दः नष्टं यत् गकारः इदानीं मया उच्चार्यते तत् अग्रिमे क्षणे न भवति वा न भवति। तो एवं सति घटादिपदानाम् उच्चारणे घटादिपदानाम् उच्चारणावसाने तन्नष्टं मन्यते। तो ऐक्ये सति घटमपि नष्टं स्यात्। घटस्य नाशः कथं कस्यापि शब्दस्य अन्यच्च मूर्तामूर्तयो मुखे अमूर्तः शब्दः अमूर्तम और पृथिव्यां मूर्तः घटादि अर्थः उभयोः यदि संयोग संबंधः तो तस्य मूर्तः नाम मूर्त यदि मुखे यत् शब्दः वर्तते तस्य नष्टे सति भूमौ यत् तस्य अर्थः विद्यते घटपटादिकं तस्यापि नाशः कथं न भवति यदि शब्दार्थयोः अविनाभाव ऐक्यम्। संयोगश्चेत् न दूरेषु वाच्यवाचकरूपश्चेत् स एव नियमः कुतः यत्तस्य वाचकत्वं हि वाच्यत्वम् अपरस्य तु। यदि वाच्यत्वम् अपरस्य वाच्यत्वं तो अस्य एषा नियमः कुतः यत्तस्य वाचकत्वं हि वाच्यवाचकयोरभेदः केचन इच्छन्ति यथा भर्तृहरिणा प्रोक्तं यत् पुरा अविभागा तु पश्यन्ति श्लोक किमस्ति रामसलायि महाभाग अविभागा तु पश्यन्ति सर्वथा संगतक्रम अविभागा तु पश्यन्ति सर्वथा संगतक्रमः। तो क्रम इत्यस्य अर्थः
वाच्य वाचक देश कालादि संबंधी इति कृतम्। राइट राइट। एवं जी जी शांतदा एवं। तो संयोगस्य वाच्य रूपक रूपश्चेत् वाच्यवाचक रूपश्चेत् यदि वाच्यवाचकयोर अभेद अभेद विपेक्षया एषा नियमः तो वाच्यवाचक रूपश्चेत् स एष नियमः कुतः यत्तस्य वाचकत्वं हि वाच्यत्वम् अपरस्य च वाच्यवाचक रूपत्ते वाच्यवाचकतान्वय इतश्च जगत्यैक्यं प्रत्यक्ष ग्रहणादपि। तो यदि यज्ञदत्त इति शब्दस्य उच्चारणेन देवदत्तस्य ग्रहणं कथं न भवति यतो हि वाच्यवाचकयोर् अभेदात्। तो तत्रापि स्वलक्षणेन योगित्वात् व्यवहार्यस्य सर्वतः लोके च अनुपपत्तिश्च अनुपपत्तिश्च प्रमा च व्यवहारगा बालमोकादि विज्ञान सदृशी कीदृशी क्रिया सविकल्प योगित्वात् यथा वस्तु ग्रह कथम। एवं एक सत्ता स्वीकारे चित्यैक्य पक्षे लोक व्यवहारम एव न प्रचलिष्यति इति चित्यैक्यम् अत्र अनेन हेतुः प्रोक्तं सिद्धान्तिना। चित्यैक्ये लोक व्यवहारम एव न प्रचलिष्यति यतो हि व्यवहारः प्रमाधीन प्रमा च चित्तत्वं तं च यावन्नाम जात्यादि योजना कलितं न भवति तावद् व्यवहारस्य अपि असंभविता। लोके च अनुपपत्तिः लोकव्यवहाराय अपि बौद्धसम्मत निर्विकल्प ज्ञानेन लोकव्यवहारा अनुपपत्तिरित्यर्थः। एतावता बौद्धमतं प्रोक्तं। बौद्धमतं स्वीकृत्य अत्र बौद्ध प्रसक्तं बौद्धमतं वर्तते शब्दार्थयोः औत्पत्तिकः यद्वा कीदृशः अपि सम्बन्धः न भवति। कदाचित् पंचपादिकायां भवता शास्त्रार्थः पठितं किम्? पंचपादिकायां वर्तते बौद्धः पृच्छति शब्दार्थयोः सम्बन्धः औत्पत्तिकः कीदृशः देशतः कालतः स्वभावतः वस्तुतः इति शब्दार्थयोरुत्पत्तिकत्वं भवता कथं स्वीक्रियते। देशतः इति नाम स्निग्धच्छायः वृक्षः इत्यादिवत् कालतः इति कृत्तिकाय किं रोहिणी कृत्तिकोदय इत्यादिवत् कालतः वा सम्बन्धः स्वभावतः वा सम्बन्धः वस्तुतः वा सम्बन्धः। एवं कृत्वा बौद्धानाम् एकैकम् आक्षेपः शब्दार्थयोर् ऐक्यविषये एकैकं कृत्वा तत्सर्वं प्रत्याचष्टं निराकृतम्। पंचपादिकायाम् अतीव शोभनं वर्तते। अस्मादपि बहु अग्रे त्याजति मन्ये। आदौ अविद्यानुमानपर्यन्तम् अविद्यायाः निरूपणपर्यन्तं तु नास्ति। बौद्धमतनिरास्य जी जी। तो लोके च अनुपपत्तिश्च तो बौद्धरीत्या लोकव्यवहारः अपि न सिद्ध्यति। लोकव्यवहाराय सविकल्पस्य योगस्य आवश्यकः सविकल्पस्य योग आवश्यकः कृते च आवश्यकः कृते च सविकल्पयोगे वस्तुनो वास्तविकं स्वरूपम् आवृतं भवति तथा भूते च कथं वस्तुनो यथार्थं ज्ञानं स्यात्। तस्मादिदं मन्तव्यं यद् एक एव पदार्थो ज्ञेयरूपेण वर्तमानः स्वविमर्शसत्तया लोकव्यवहाराय तेन रूपेण प्रकाश्यते। पदार्थानां परमार्थतो भिन्नत्वस्वीकारे ग्रहः ज्ञानः कुतः कस्मात् न कदापि भविष्यति इत्यर्थः। सविकल्पस्य योगित्वात् यथा वस्तु ग्रह कथम तेन ज्ञेयम् एकमेव वस्तु भिन्ने ग्रह कुतम् ज्ञेयम् एकमेव वस्तु भिन्ने ग्रह कुतम् कुतः तथानुमानं च भवेद् भूमागनयोरन्वये क्वचित् अपूर्वगृहीतकालेऽपि तत्कालं गतयोर्द्वयोः अग्रहीतेन गृहीतः सम्बन्धोऽग्निः प्रतीयते। ज्ञेयमेकमेव वस्तु
भिन्ने ग्रह कुतम ये तत्सर्वं बौद्धमतं तर्हि एव तस्माद् इदं मन्तव्यं यद् एक एव पदार्थो ज्ञेयरूपेण वर्तते। एतावता स्पष्टं बौद्धानाम् अनुपपत्तिं निराकृत्य जी निराक्रियते अनुपत्तिः निराकृतं तेन ज्ञेयम् एकमेव वस्तु भिन्ने ग्रहः कुतं तेन तेन रूपेण प्रकाशते पदार्थानां परमार्थतः। तो येषां भिन्नस्तु न कुतोपि इत्यर्थः। तथानुमानं न भवेत् धूमाग्नयोरन्वये क्वचित् अन्वये क्वचित् अनुमानं न भवति। अपूर्वयोर्गृहीतेऽपि तत्कालं गतयोर्द्वयोः अविनाभाव धूमाग्नि आदाय अविनाभाव निश्चयो जातः तौ क्षणिकत्वाद् विनष्टौ तयोर्ज्ञानमपि नास्ति। एकतत्वात् महानसादौ ये धूमादिलक्षणं विना एव न हि किम् अधुना ययोर्धूमाग्नयोर् अनुमितिकाले ज्ञानं जायते तौ तु अपूर्वौ अजातपूर्वौ इत्यर्थः। एवं धूमाग्नियोर अविनाभावाग्रहे अर्थात व्याप्तिस्मरणाभावे वर्तमानया धूमाग्नियोः सम्बन्धः न गृहीतः ज्ञातः स्यात्। तेन अग्नेः प्रतीतिरनुमानं न संभवति। तस्मात् एका शिवस्वरूपचित्वात्मकसत्तया सामान्या स्वीकार्या यः सर्वकाले विद्यमाना धूमादिना अग्न्यादिकम् अनुमापयति इत्यर्थः। ये यस्य सामान्यम् अविशेषं चेद अविशेषात् कुतः प्रमा विशेषस्य अपूर्वत्वे कथं चाति समन्वये एतावता अधिगतं नहीं। स्पष्टं न किञ्चित् बौद्धमतं ज्ञात्वा इदं स्पष्टं स्यादिति मन्ये भविष्यति इति मन्ये। अच्छा सादृश्याद् अथ चेतनास्ति यथात्म्येन समागमः अथ चित्तैक्यं चित्तेः चित्यैक्यम् अत्र अनुमानेन अपि साध्यते। तस्माद् तेन अग्नेः प्रतीतिरनुमानं न संभवति। धूमाग्नयोरविनाभावाग्रहे अर्थात व्याप्तिस्मरणाभावे वर्तमानया धूमाग्नयोः सम्बन्धः न गृहीतः स्यात्। तेन अग्नेः प्रतीतिरनुमानं न संभवति। तो यत्र यत्र इति स्थाने यदि यदा यदा इति उक्ते सति स्पष्टतरं भवति। न च वा अत्र अनुमानत्वं धूमतः केवलात् धूमतः एव अनुमानत्वं न भवति। तत्र अतिव्याप्तिः वर्तते। महानसे तडागादौ तत्र अतिव्याप्तिः वर्तते न वा? अतिव्याप्ति तडागादौ तो केवलं धूमतः एव केवलात् धूमतः एव अत्र अनुमानत्वं न भवति। तत्सम्बन्धः तथोच्यते। अग्निवह्निसम्बन्धात् यदि स्यात् चेत् सम्बन्धे दुष्टता न च द्विनिष्ठत्वाद् एकतरग्रहणात् नापि तद्ग्रहः धूमदृष्ट्यात् कल्प्येत वह्निस्तद्योगितामपि इतरेतरदोषोऽत्र दुर्निवारः प्रसज्यते। तो अत्र अन्योन्याश्रयत्वदोषम् आक्षिप्य अनेन अनुमानं प्रत्याचष्टम्। अनुमानं निरागतम्। तस्य सामान्यचित्तस्य चित्तस्य स्वातन्त्र्यं स्फुरयति। अग्रहीते न गृहीतः सम्बन्धो अग्निः प्रतीयते इति यावत् स्पष्टमेव। येषां वादिमतम् एतत्। यावत् न वह्निकलना न योगकलना भवेत् तावद् वा योगकलना न वह्निकलना क्षमा। इतरेतरदोषाः कीदृशः वर्तते? यत्र यत्र धूमः तत्र तत्र वह्नि। यावत् वह्निकलना न स्यात् तत्र धूमेनस्य योगकलना न भवति। यावत् धूम्र इति अनेन व्याप्त्या धूम्रेण ये अस्य
योगः योगः संयोग इति अर्थः। तत्र वह्निकलना न भवति। यावद्वा योगकलना धूमाग्नि योगकलना नास्ति तावद् वह्निकलना न भवति। आप्तत् वाक्याद् अथास्ति तत्सत्यत्वे दृढामतिः न राजते यवो ययो किम् ये किमस्ति ययो वक्ता न राजते हि यो वक्ता सत्यभाषी कदाचन सोऽप्यन्यथा प्रदर्श्येत अक्षय तस्य सामान्यचित्तस्य स्वातन्त्र्यं स्फुरयति सामान्यवत् अयः अयो वक्ता राजते सत्यभाषी न भवति इति। एवं राजते अयो वक्ता सत्यभाषी कदाचन न भवति सोऽप्यन्यथा राजते हि यो वक्ता वा नहीं राजते अयः इति यः वदति रजतं दृष्ट्वा अच्छा अयः पिण्डमिति यः वदेत् अयः इति अयः लोहा लोहा एवम् अयः ज्ञायते ये न राजते हि अयो वक्ता सत्यभाषी कदाचन न भवति जी सोऽप्यन्यथा प्रदर्श्येत अक्षयतो रागद्वेषयोः पित्रादेरप्यसत्यत्वं तथान्यत्र न निश्चयः। ननु बहुधनाम सामान्याभावाद् अनुमाभावः सादृश्यम् आदाय तु अनुमितिर्भविष्यति एव इत्याशङ्क्य सादृश्यादिति। यदि सादृश्येन हेतुना अनुमानं साधयितुम् इच्छति भवान् तर्हि इदमप्यसम्भवम् यतो हि सादृश्यं तु सम्बन्धः यथार्थतां नावहति। सादृश्यं हि तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वं भवति। अत्र तु वर्तमानातीतयोर्धूमाग्नि युग्मकयोः नास्ति सर्वथा भेदः। अस्य एतावता अच्छा नास्ति भेदः नास्ति यस्मात् संबंधः वा स्यात् न वा पुरो दृश्यमानेन केवलेन धूमाग्नेरनुमिति स्यात् सांप्रतिकस्य वह्नेरभावात्। तत्र तडागादो अतिव्याप्तिः न च धूमस्याग्नेः सम्बन्धानुमानं स्यात् इति वाच्यं। तत्र सम्बन्धे द्विष्ठतया अभावात् द्विष्ठता द्वयोर्भावः भवति किम् सम्बन्धः द्विनिष्ठः स्यात् विशिष्टबुद्धिनियामक उभयनिष्ठः। अत्र तु भवन्मते सत्तासामान्य अनङ्गीकारे सम्बन्धस्य दुष्टत्वं न सिद्ध्यति। सम्बन्धस्य द्विनिष्ठत्वात् तस्य च भवनमते असिद्धत्वात् इतरस्य धूमस्य ग्रहणात् प्रत्यक्षदर्शनात् तद्ग्रह वह्निर्ज्ञानम् अनुमतिर्वा नापि न भविष्यति इत्यर्थः। तत्सम्बन्धाद् अथोच्यते सम्बन्धे दुष्टता न च द्विनिष्ठस्य ये भवन्मति वादिमतम् एतत्। धूमदृष्ट्याथ कल्प्येत वह्निस्तद्योगितापि च इतरेतरदोषोऽत्र दुर्निवारः प्रसज्यते। इतरेतरः कश्चित् दोषः भवति किम् अन्योन्याश्रयः इतरेतरदोषः भवति। अन्योन्याश्रयः इत्येव स्यात्। यावन्न वह्निकलना न योगकलना भवेत् यावद्वा योगकलना न वह्निकलना क्षमा। ये द्विवारम् आगतं पूर्वमपि आगतम्। आप्तवाक्यात् अधास्तिह तत्सत्यत्वे दृढामति न राजते द्वयोर्वक्ता सत्यभाषी कदाचन। पुरा ययो वक्ता लिखितम् अत्र द्वयो वक्ता। ये मन्ये केनचित् पाण्डुलिपि इत्यत्र ये अर्थाः सन्ति तद्विधा प्रकाशितम्। अनेन ये इदमेव पुनः आगतमिति मन्ये ययो वक्ता इति हि यो वक्ता इति स्थाने द्वयोर्वक्ता इति लिखितम्। नहीं
आप्तवाक्यम् वाक्याद् अथास्ति तत्सत्यत्वे दृढामतिः न राजते द्वयोर्वक्ता सत्यभाषी कदाचन सोऽप्यन्यथा प्रदर्शिता क्षयतो रागद्वेषयोः पित्रादेरप्यसत्यत्वं तत्रन्यत्र न संशयः न निश्चयः। न निश्चयः। रागद्वेषयोः सविवर्तते यदि पित्रादीनाम् ईदृशी स्थितिः तर्हि अन्यत्र सामान्यजने कथं यथार्थस्य निश्चयः स्यात्। पित्रादेरप्यसत्यत्वं येषां परम्परया ये ह्ययो वक्ता द्वयो वक्ता इति द्वयोर्वक्ता सत्यभाषी न भवति। यदि पित्रादीनामपि उभयोः वक्तृत्वं स्यात् चेत् तर्हि अन्येषां तेषां पुत्रादिषु सत्यत्वं कथं सम्भवति इति अयमेव अर्थः भविष्यति। अन्यत् किमपि वा? प्रकृते च द्वयोर्वक्तृत्वं नास्ति, सोऽपि अन्यथा प्रदर्शेत अक्षयतो रागद्वेषयोः यावत्पर्यन्तं क्षयो न भवति तस्मात् अक्षयतः सः एवम् अन्यथा प्रदर्शेत राजते हयः इति प्रदर्शेत। तस्माद् भेदे भेदवादस्वीकारे पदार्थानां ग्रह ज्ञानम् आदिना सम्बन्धः न युज्यते अर्थात न संगच्छति। तस्मात् न भेदे भावानां तद्गृहादपि युज्यते तद्गृहादि अपि युज्यते क्षणभंगपरामर्शात् अप्येतद् उपपद्यते। इदानीं क्षणभंगपरामर्शः उपस्थितः। क्षणभंगदृष्ट्या शक्ताशक्तविकल्पैः दीपज्वालाद्युदाहृतैः स्थिरतानुपपन्नाते प्रत्यक्षेणापि च स्थिताः। इदं सम्यक् स्पष्टं। अच्छा, केनचित् विदुषा अस्य टीका अपि कृतं, तां च किञ्चित् विचारयिष्यामः। अथ क्षणभङ्गदृष्ट्यापि पदार्थानां ज्ञानानुपत्तिं प्रदर्शयितुम् उपक्रमते। क्षणभङ्ग इति क्षणभङ्गवादविचारेण अपि एतदेव सिद्ध्यते। ये बौद्धानां मन्ये पुरा घटादीनां किं ये परमाणुवादी संघातः इत्येव घटाद्याकारेण स्फुरति इत्यनेन सौतान्तिकमतं निराकृतं। तदनेन योगाचाराः निराकृताः। अद्यावधिका योगाचाराः माध्यमिकाः एतावता माध्यमिकाः असत्कृताः। इदानीम् इतः परं क्षणिकविज्ञानवादः निरस्यते। क्षणभङ्गदृष्ट्यापि एवं यदि पौर्वापर्यं विचार्य एवमेव श्लिष्टतरं प्रतीयते। अथ क्षणभङ्गदृष्ट्यापि पदार्थानां ज्ञानानुपपत्तिं क्षणभङ्गपरामर्शादपि एतदुपपद्यते। शक्तविकल्पैः दीपज्वाला द्युदाहृतैः स्थिरतानुपपन्नाते प्रत्यक्षेणापि च स्थिताः। स्थिरत्वं क्षणिकत्वं च क्षणिकत्वं च प्रमाणां चिन्तया स्थितं। यः भवन्ति बहूनां प्रमाणां तेषां स्थिरत्वं च क्षणिकत्वं च प्रमाणां चिन्तया स्थितम् अप्यसंवादरूपं च विरुद्धं तत् कथं भवेत्। एवं प्रमाद अविसंवादी रूपा न भवेत्। क्षणभङ्गवादविचारेणापि एतदेव सिद्ध्यति। यथा हि पदार्थानां क्षणिकत्वसिद्धये युक्तिद्वयी प्रदर्शते बौद्धैः। शक्ताशक्तिविकल्पः दीपज्वाला चेति। शक्ताशक्तिविकल्पः तत्राद्या यथा अस्मिन् संसारे पदार्थाः अर्थक्रियाकारित्वे समर्थाः असमर्थाः वा। यदि समर्थाः चर्मवत् समर्थाः
तर्हि चर्मा नित्यं यद् यद् यदैव यद् तदैव सर्वे पदार्थाः अनित्या क्षणिका इत्यर्थः। यदि यदि च असमर्था आकाशवत् तर्हि निष्प्रयोजना अस्ति। तदुक्तं उक्तं येभ्यः बौद्धाधिकारे जी बौद्धाधिकारे वर्षातपाभ्यां किं व्योम्नश्चर्मणि अस्ति तयोः फलम् जी जी चर्मोपमश्चेत् सो नित्यः चेद सत्फलः सो नित्यः गगनश्चेत् चर्मोपमश्चेत् सो नित्यः जी सो नित्यः व्योमवच्चेत् स चेत् असत्फलः व्योमवत् चेत् व्योमवत् नाम गगनवत् गगनवत्। तस्मात् सर्वेऽपि पदार्थाः अर्थक्रियाकारिणाः क्षणिकाः एकस्तु शक्ताशक्तिविकल्पः इति अनया युक्त्या बौद्धेन साधितम्। जी दीपज्वाला यथा दीपज्वाला प्रतिक्षणं नश्यमाना अपि स्थायिनी एव प्रतीयते एवमेव सर्वेऽपि भावाः द्वितीयक्षणविध्वंसिनोऽपि स्थायिनः प्रतिभान्ति। बृहदारण्यकभाष्ये अस्य बहु अस्माभिः भाष्यवार्तिके किं विचारितम् एतत् न एतावत् नासीत् तत्र अष्टक्षणावस्था एव तावत् आसीत्। अग्रे भविष्यति उष्ट्रलघुन्यायेन क्षणिकविज्ञानवादिनां मतेनैव क्षणिकविज्ञानवादः खण्ड्यते। कथं खण्ड्यते यत् अग्रिमस्य क्षणस्य उत्पत्तिः येषामेव युक्त्या न सम्भवति। ये क्षणविध्वंसिनोऽपि स्थायिनः प्रतिभान्ति। तो येभ्यः कश्चित् जीवसन्तान क्षणिकत्वविज्ञानसन्तानधारा इत्यादि किमपि परिकल्प्यते। बौद्धदर्शने अस्य अभूतपरिकल्पः इति नाम भवति। अभूतपरिकल्पः यथा अस्माभिः कल्प्यते आरोपिताकारः केवलं कार्यसिद्ध्यर्थं। बुद्धेन किमपि स्वतः ग्रन्थः कश्चन लिखितो वा स्वमतस्थापनाय? स्वमतस्थापनाय एकं सूत्रं वर्तते। प्रतीत्यसमुत्पाद सूत्रं वर्तते कश्चित्। तदेवं प्रसिद्धिः वर्तते तेषु यत् इदानीं भगवान् बुद्धः बुद्धत्वं प्राप्तः सम्यक् सम्बुद्धः अभूत् तदानीं तेन अविद्याप्रतीत्यः संस्कारः संस्कारात् संज्ञा नामरूपात् किं नामधेयः षडायतनानि षडायतनेभ्यः षडायन प्रतीत्यं भवति अन्योन्यजन्यजनकत्वभावः एतेषां भवति। षडायतनं पश्चात् वेदना तदनन्तरं वेदनायाः अनन्तरं किं भवति वेदनायाः अनन्तरं स्पर्शः विषयाणां स्पर्शः तेषां सङ्गः उपपादः तदनन्तरं भवः तदनन्तरं जातिः तदनन्तरं जन्ममृत्युरूपसंसारः पुनः संसारः आविद्यकं तु एभ्यः अपि मन्यते। किन्तु भगवता बुद्धेन एवं विधः जागति प्रक्रिया स्वज्ञानचक्षुषा उपलब्धा। तो प्रतीत्य समुत्पाद एव बुद्धस्य प्रथमाकृतिः मन्यते। अन्या तु अतीवरवाचिनः। तदेव तत्कृतित्वेन इदानीं यदि चत्वारि मतानि सौत्रान्तिक वैभाषिक इत्यादीनि तन्मूलं किमपि बौद्धग्रन्थः वर्तते अथवा एवमेव चलति इति प्रष्टुं मया एव पृष्टं ज्ञातुं मन्ये क्षणिकत्वविज्ञानवादिनः श्रेष्ठतराः भवन्ति। मुख्ये जगतः क्षणिकत्वे कृतकत्वे नश्वरत्वे ये जनाः न व्युत्पन्नाः न व्युत्पादय ये अनधिकृताः सन्ति तत् रहस्यम् अधिगन्तुं तेषां कृते वैभाषिक सौतान्त्रिक योगाचार इत्यादि वैकल्पिकं भवति। यथा यापि ये ज्ञाने अनधिकृताः तु शून्यवादस्तु नोक्तः खलु स्वसूत्रेषु। शून्यवादः तत्र तु शून्यवादः अस्मिन्
प्रत्यक्षं नास्ति। शून्यम् इति पदं तु न प्रयुज्यते अस्मिन् बौद्धे। इदानीं बुद्धत्वं प्राप्तः जी भगवान् बुद्धः, अस्माकं मते तु बुद्धः विष्णोः जी नवमः भवतः नवमः अवतारः। जी तो नवमः अवतारः भगवान् यदानीं भगवान् बुद्धः यदानीं बुद्धत्वं प्राप्तः तदानीं तेन सर्वं संसारः संस्कारादिक्रमेण भवजाति दुःख जरा मृत्युपर्यन्तं तत्सर्वम् आविद्यकं स्वीकृतं, यत् अविद्यायाः सम्पूर्णं जातं। यदा अस्माभिः सा विद्या तत्कृतो बन्धस्तन्नाशो मोक्ष उच्यते। अविद्याया बन्धः भवति, अविद्यायाः नाशे सति मोक्षः भवति। तद् अविद्या यावत्तु सामान्यं, किन्तु अस्मिन् पदे प्रतीत्य समुत्पादे शून्यम् इति पदं नास्ति। जी तदेव तदेव पृच्छामि। शून्यम् इति पदम् अग्रेभ्यः वसुबन्धु इत्यादि वसुबन्धु या धर्मकीर्ति इत्यादिना शून्यवाद इति कृत्वा किमपि विलक्षणं प्रसारितम्। इत्युक्ते आचार्य भगवत्पादानां काले तेषाम् एतादृशग्रन्थाः उपलब्धाः नासन् इति वक्तुं शक्यते वा? आमां सर्वथा वक्तुं शक्यते। यतोहि कठोपनिषद्भाष्ये जी तत्संस्थो ब्रह्मसंस्थो मर्तत्वमेति इत्यस्य व्याख्या भाष्यावसरे भगवान् भाष्यकारः लिखति यत् ये तत्संस्थो ब्रह्मसंस्थो मर्तत्वमेति जी सर्वकर्म प्राणपूर्वकं ब्रह्मसंस्थया अवस्थानस्य किं फलं? तत्तु बौद्धापि सन्ति, चार्वाकापि सर्वे जडालस्य तया चार्वाकापि कर्मसु प्रवृत्तिं न इच्छन्ति, बौद्धादयः अपि न इच्छन्ति, अन्ये सांख्यादयः अपि न इच्छन्ति। एकैकं कृत्वा येषां मते या सर्वकर्म प्राणपूर्वकं ज्ञाननिष्ठया अवस्थितिः वर्तते तत् भगवता भाष्यकारेण पृथक् पृथक् तत्र प्रतिपादितं। यत्तु बौद्धैः शून्यत्वात् कर्मत्यागो विधीयते सोऽप्यसत्। शून्यत्वा अभ्युपगन्तुरभ्युपगमात्, शून्यत्वा अभ्युपगन्तुरभ्युपगमात्। कठोपनिषदे भवता कदाचित् भवता स्मर्यते, भवान् तु तस्य प्रोफेसर् वर्तते, तत्र येषां मतं प्रत्याचष्टं। कदाचित् एवं वादिभिः आशङ्क्यते कि किम् एतावता एकस्मिन् पङ्क्तौ सर्वं बौद्धमतं खण्डितं स्यात्। बौद्धानां तु बहु विपुलं साहित्यं वर्तते। येषां प्रमाणवार्तिकं यदि कश्चित् अवलोकयेत् तो प्रमाणवार्तिककारेण वराकेण सम्पूर्णम् अधीतं। किन्तु तत् भामती अधीता, भामती इत्यस्मात् सर्वम् अर्वाचीनं। मया पृच्छते इत्युक्तौ श्रीचरणः, यः शून्यवादः बौद्धग्रन्थेषु दृश्यते सः अस्माकम् अनिर्वचनीयवादरीत्यैव वर्तते, अविद्या इत्यादिकं तद्रीत्यैव वर्तते। अतः तथा खण्डनं तु न कृतं। यत्र यत्र आचार्यैः शून्यमिति खण्डनं कृतं तत्तु अन्यया रीत्या खण्डितम्। अतः मया एव अनुमीयते तत्काले शून्यवादः इदानीं यादृशः बौद्धानां शून्यवादः दृश्यते तादृश भगवदाचार्याणां काले तादृश मतं गौडपादाचार्याणां काले शून्यवादः आसीत्, किन्तु तत्र इमेपि यथा अलातशान्तिप्रकरणे एभ्यः दृष्टसृष्टिवादप्रक्रिया अपि यथावत् वर्तते, बौद्धेषु अपि तथैव वर्तते, किन्तु इमे निरधिष्ठानम् इच्छन्ति। येषाम् इमेपि भ्रमम् इच्छन्ति, स्फुरत्ता स्पन्दनं सर्वं सामान्यं, किन्तु एभ्यः सदधिष्ठानं न स्वीक्रियते। तथैव निरधिष्ठान भ्रमवादिनः बौद्धाः। तर्ह्येव इमे, यतो हि येषाम् अधिष्ठानम् एव नास्ति, असत्य अधिष्ठाने यदि किमपि कल्प्यते तस्यापि सत्ता नास्ति, अत एव असत्यातिवादिनः। येषां मते न तु अस्ति न तु भाति। एतावता बौद्धदर्शनं पुरापि आसीत्। भाष्यकार भगवतां पूर्ववर्तीषु गौडपादाचार्याणां मतेपि
एवं नैतद्बुद्धेन भाषितम् इत्यनेन सर्वे ये केचन प्रच्छन्न बौद्धत्वम् आशंक ये यैः प्रच्छन्न बौद्धाः खलु इमे एवं विधा प्रत्याक्षेपाः एकेन नैतद्बुद्धेन भाषितम् इत्यनेन सर्वे असत्कृताः निराकृताः सन्ति। यावन्न सर्वभावानाम् एकत्वेन व्यवस्थितिः परेण क्षणभङ्गस्य परामर्शागमः कुतः। अतएव यावत् सर्वभावानाम् एकत्वेन स्थितिः शुभगन्तुरभ्युपगमात् चित्यैक्यं विना परमेश्वरस्य ऐक्यं विना सर्वात्मनः परमात्मनः शिवस्य ऐक्यं विना क्षणभङ्गस्य परामर्शागमः न भवति, न सिद्ध्यति वा? एकत्वेन परेण क्षणभङ्गस्य परामर्शागमः कुतः। यावत् न सर्वभावानाम् एकत्वेन व्यवस्थितिः, यावत् सर्वे भावाः एकः भगवान् एकत्वेन सर्वात्मभावेन परमेश्वरः स्थितः इति यावत् न स्वीक्रियते तावत् परेण क्षणभङ्गस्य परामर्शागमः कुतः। क्षणद्वयोरन्तर्वर्ती किमस्ति अग्रिम अष्टक्षणावस्थासु एकापि अवस्था न सिद्ध्यते। अष्टक्षणावस्थासु अग्रिमः क्षणः कथं जायते इत्यपि न सिद्ध्यति। अस्य कृतेभ्यः अस्य धारावाहिकतायाः शास्त्रार्थः वर्तते। येषां धारावाहिकतानां ये मधुसूदन स्वामिना अपि सम्यक् अस्य व्याख्यायां प्रतिपादितम् अस्ति। जीवक्षणिकत्व विज्ञान संतान धारायाः ईश्वर क्षणिकत्व विज्ञान संतान धारायाम् उच्छेदः भवति। निर्वाणम् इति यत् अस्माभिः मन्यते तस्मिन् निर्वाणदशायां तु एभ्यः जीव क्षणिकत्व विज्ञान संतान धारायाः ईश्वर क्षणिकत्व विज्ञान संतान धारायाम् उच्छेदः मन्यते। ततोपि यदि क्षणिकत्व विज्ञान संतान धारा मन्यतेभ्यः तो अत्र तु बौद्धानाम् एव चिरञ्जीवित्वं भवति। कथम्? अस्माकं मतम् एव एतत्। यदि क्षणिकत्व विज्ञानस्य संतानधारा अपि नाम कश्चित् भवति तो वयमपि तदैव इच्छामः। ततोपि एतत् शिवात्मत्वं भावानाम् उपपद्यते तथार्थावगतिर्वाक्यात् पदाद्वा नोपपद्यते। क्षणिकत्वेन विज्ञान शब्दानाम् अनभिव्यक्तितोऽपि वा स्फोटाभिव्यङ्ग्यपक्षे तु तत्रापि क्रमता कथम्। इदानीं बौद्धानां क्षणिकत्वं वैयाकरणानां स्फोटवादः वादयो अत्र मन्ये वैयाकरणाः बौद्धाः वैयाकरणाः पूर्वपक्षिणः और बौद्धाः उत्तरपक्षिणः शैवः चित्यैक्यत्ववादिनः आगमिकाः सिद्धान्तिनः पूर्वपक्षः उत्तरपक्षः सिद्धान्ति एवं विधा शास्त्रार्थः इतः परं चलिष्यति। तत् श्वः पूरयिष्यामः। अत्र तु अद्य विलम्बः जातः। ह्यः भवता चक्रार्चनादिकं कृतं किं सम्पादितम्? अच्छा सम्पादितं नारायण भवता वाञ्छाकल्पता इत्यादिकं सर्वं समीचीनं चलति। इमे द्विवेद महाभागा के अन्य के आसे राजेंद्र किं नामधेय राजेंद्र द्विवेदी महाभागानं विलासः को वर्तते? विश्वनाथ संस्कृत महाविद्यालये पाठयन्ति सम्पदा। अच्छा अध्यापक। पूर्वं तत्र पाठितं मया तत्र। इदानीम् अहम् अबुधाबी मध्ये अस्मि। अच्छा ओहो ये ते द्वे मादा ये कदाचित् भाष्यपारायणे आगच्छन्ति। इदानीं प्रत्यभिज्ञातः। ठीक शोभनं। सम्प्रति अबुधाबी मध्ये भवान् विराजमानः? अच्छा तत्र काचित् ये करोना बाधा तु नास्ति लॉकडाउन इत्यादि? लॉकडाउन अस्ति अत्रापि अस्ति तत्र तादृशं नास्ति यादृशं तत्र भारते अस्ति तादृशं नास्ति।
अच्छा, शोभनम्, अतीव शोभनं। वाक्। तो इदानीं सम्प्रति अबुधाबि इत्यस्मात् भवतां संयोगः भवति किम्? आं भारत